discuss these things when it comes to the language analyzer. First one is parser, and the other one is grammar, and the third one is grammar formalism. अत्र कश्चन टङ्कण दोषः वर्तते, फार्मलिजम् इति भवेत्, फार्मलिजम् इति वर्तते, तत् अस्तु. अनन्तरं कारक रिलेशन्स्, नान् कारक रिलेशन्स् इति वर्तते. तत्र पार्सर् विषये अहं किञ्चित् वदामि. So parser, so what is the meaning of parser? So it will parse. What does it mean? नाम विश्लेषणं यत् करोति तस्य पार्सर् इति व्यवहारः. विश्लेषणं यत् करोति तस्य पार्सर् इति व्यवहारः लिंग्विस्टिक्स् मध्ये. तर्हि कस्य विश्लेषणं करोति? पदानां वा वाक्यानां वा? इत्युक्ते अस्माकं तावत् वाक्यमेव मुख्यं भवति, अतः वाक्यानां विश्लेषणं यद् भवति येन भवति तस्य पार्सर् इति व्यवहारः. आचार्यः लिंग्विस्टिक्स् मध्ये शब्दः न्यूनः वर्तते. शब्दः न्यूनः. ओके, अधुना आगच्छति? अधुना चिन्ता नास्ति, नास्ति. हाँ, so when it comes to this linguistics, so the parser, the meaning of parser is it will analyze the sentence. So what do we mean by analysis of a sentence? So it will identify the relations in a sentence. So how a particular word is being related to the kriya pada. So it will explain all those things when it comes to the linguistics. But what about in NLP or computational linguistics? What is the meaning of parser? So here also you can think the same thing. Whatever we have discussed in the case of linguistics, that will be applicable in the case of computational linguistics or NLP. But apart from that, it will show us the pictorial representation of the analysis. नाम वाक्ये यानि विश्लेषणानि वर्तन्ते तेषां समेषां विश्लेषणानां नाम चित्रात्मकरूपेण यन्त्रमाध्यमेन अस्माभिः क्रियते. तस्य पार्सर् इति व्यवहारः कंप्यूटेशनल लिंग्विस्टिक्स मध्ये अथवा NLP मध्ये. तत्र उभयत्रापि आचार्यः एकवारमपि उच्यताम्, एकवारमपि. हाँ, तत्र लिंग्विस्टिक्स मध्ये अथवा NLP कंप्यूटेशनल लिंग्विस्टिक्स मध्ये पार्सर् इत्यस्य विश्लेषणम् इत्येव अर्थः. एवं वाक्यस्य विश्लेषणं यत् करोति तस्य पार्सर् इति व्यवहारः. किन्तु NLP मध्ये किं भवति इत्युक्ते तत्र यत् विश्लेषणं कृतं यन्त्रेण तत् चित्रात्मकरूपेण अस्मभ्यं प्रददाति. तत् कथमिति एकवारं वदामि, एकवारं दर्शयामि. एकं निमेषं, येन भवताम् अवगमः भवितुम् अर्हति. हाँ, एकं निमेषं. हाँ, अत्र एकं वाक्यं मया दत्तमस्ति. दशरथस्य पुत्रः रामः नगरे कोशात् हस्तेन ब्राह्मणाय धनं ददाति. So this is the sentence and I have given this sentence as an input to this particular system. So I will come back how to open this particular system, but for the time being I have given this input. नाम input रूपेण मया इदं वाक्यं दत्तं. तत्र पश्यन्तु, हिंदी भाषायां तस्य अनुवादः वर्तते. अत्र यदि एवं पश्यन्ति चेत् भवन्तः द्रष्टुं शक्नुवन्ति वा? इदम् आम् आम् द्रष्टुं शक्नुवन्ति उत न? आम् आम्. हाँ, अत्र पश्यन्तु. हाँ, दृश्यते दृश्यते. अत्र ददाति इति क्रियापदं वर्तते. एवं तस्य नाम बहूनि तत्र पदानि वर्तन्ते, अतः तत् मुख्यं वर्तते. दिस् इस् द हेड् वर्ड्, नाम मुख्य विशेष्यम् इति वक्तुं शक्यते. अनन्तरं
अत्र पश्यन्तु दशरथस्य पुत्रः रामः अनयोः मध्ये कः सम्बन्धः दशरथस्य अनन्तरं पुत्रः अनयोः मध्ये षष्ठी सम्बन्धः वर्तते एवं पुत्रः रामः अभेदसम्बन्धः पुत्र एव रामः अभेदसम्बन्धः रामः अनन्तरं ददाति अनयोः मध्ये कः सम्बन्धः वर्तते एतत् सर्वं विश्लेषणमेव खलु कर्तृत्वेन रूपेण तत्र क्रियायाम् अन्वेति अनन्तरं नगरे इत्यस्य अधिकरणमिति वर्तते अनन्तरं कोशात् कस्मात् ददाति धनम् इत्युक्ते कोशात् ददाति तत्र विभागः वर्तते कथं ददाति हस्तेन ददाति करणं वर्तते एवम् एतत् सर्वमपि विश्लेषणं यन्त्रमाध्यमेन अस्माभिः विश्लेषणं कर्तुं शक्यते विश्लिष्य अस्माभिः ग्राफ् रूपेण दर्शयितुं शक्यते दिस् इस् काल्ड् पिक्टोरियल् रिप्रेसेण्टेशन् so this is the thing which differs from linguistics actually when it comes to this computational linguistics or NLP. So this is the additional information. When it comes to linguistics, we will say, okay, these are the analysis. So this is the karta, that is the karma, and someone is the karana, and so on. We will explain. But when it comes to this NLP or computational linguistics, when you give the sentence as an input, then it will generate that as an output by producing this analysis. एवं अवगमः जातः क्लेशः अस्ति तत्र उपपदविभक्तिर्भवति तर्हि तत् अनन्तरं वदामि let me stick to this particular thing. So if you have any doubts regarding this you can ask me. यस्य कस्यापि संशयः वर्तते चेत् मां प्रष्टुं शक्नुवन्ति regarding the parser. So this entire thing is called a program actually. We have written a program. Based on this program the system will show the output. अस्माभिः कश्चन नाम किञ्चित् प्रोग्राम लिखितमस्ति तत् प्रोग्राम अनुसृत्य एतत् सर्वमपि ददाति औट्पुट् एवं भवतु पुनः तत्र गच्छामः विषयं प्रति हा अत्र एकं वक्तव्यमस्ति पुस्तके भवन्तः पश्यन्ति चेत् अत्र लिखितमस्ति parsing process makes us of two components, a parser which is a procedural component that is called a computer program and a grammar which is declarative. एतत् अवश्यं ज्ञातव्यमस्ति अस्माभिः तत्र पार्सर् विषये अधुना दृष्टं खलु तर्हि ग्रामर् विच इस् डिक्लरेटिव् इत्यस्य अर्थः कः इत्युक्ते तत्र ग्रामर् मध्ये किं भवति इत्युक्ते यदि अयं क्रमः वर्तते एवम् अस्ति चेत् एवं करोतु नाम यदि कर्तरिप्रयोगः वर्तते यदि कर्ता नाम प्रथमविभक्तौ भवति चेत् तदा कर्ता इति अस्माभिः तत्र अङ्कनं कर्तव्यं यदि द्वितीयविभक्तौ यत्किमपि वर्तते चेत् तस्य कर्म इति भवितुम् अर्हति कर्म कारकं भवितुम् अर्हति इत्येवं ग्रामर् वर्तते खलु नाम कंडीशन्स दृष्ट्वा यदि एवं एग्रीमेंट्स भवन्ति खलु तिङ् समानाधिकरणे प्रथमा भवतु रामः ग्रामं गच्छति अत्र रामः अनन्तरं गमनक्रिया मध्ये तावत् कश्चन सम्बन्धः वर्तते एवं ग्रामम् इति तत्र फलं भवति अतः तस्य कर्मसंज्ञा भवति एतत् सर्वमपि व्याकरणं दृष्ट्वा अस्माभिः एतत् सर्वं कर्तुं शक्यते नाम एवम् अस्ति चेत् तस्य अङ्कनम् एवं भवितुम् अर्हति कर्ता वा कर्म वा करणं वा एतत् सर्वं भवितुम् अर्हति इति नाम तदेव डिक्लरेटिव् इत्युक्ते एवं कंडीशन् भवति चेत् एवं मार्क् करणीयम् इति तत्र अन्यद् वाक्यम् उक्तं तैः द ग्रामर् चेञ्जस् डिपेण्डिङ्ग् आन् द लैंग्वेज टु बि पार्स्ड् वैल् द पार्सर् रिमेन्स् अनचेञ्ज्ड् पश्यन्तु पार्सर् इत्युक्ते कंप्यूटर प्रोग्राम् इति मया आदौ एव उक्तं खलु ग्रामर् यद् भवति भाषानुगुणं तावत् भिद्यते बह्व्यः भाषाः भवन्ति तेषां व्याकरणानि भिन्नानि भवितुम् अर्हन्ति किन्तु पार्सर् यद् भवति नाम ग्रामर् अनुसृत्य अस्माभिः यत्किमपि पार्सर् लिख्यते चेत् तत् कदापि न परिवर्तयितुं शक्यते तत् तदेव भवति अस्य आशयः कः इति स्पष्टं वदामि तत्र पार्सर् इत्युक्ते एकं ग्रामर् अस्ति खलु तद् नाम प्रोग्राम् भवति खलु कंप्यूटर् प्रोग्राम् मध्ये किं लिख्यते इत्युक्ते अत्र बहवः सम्बन्धाः भवितुम् अर्हन्ति किन्तु पार्सर् किं करोति इत्युक्ते अत्र एवम् अयं क्रमः भवति चेत्
अस्य सम्बन्धः अयमेव, नाम द्वयोः पदयोः मध्ये सम्बन्धः अयमेव, अन्यः कश्चन सम्बन्धः भवितुं नार्हति इति तत्र कन्स्ट्रेंट् स्थापयति, नियमान् तत्र स्थापयति। अतः पार्सर् कदापि न भिद्यते। लैंग्वेज नाम ग्रामर तावत् भिद्यते, किन्तु पार्सर् तदेव भवति। कंप्यूटर प्रोग्राम एवमेव भवति, या कापि भाषा भवतु, तत्र अस्माभिः नियमाः एवं स्थाप्यन्ते, एवं भवति चेत् एवं करोतु कार्यम् इति। अतः पार्सर् कदापि न भिद्यते, ग्रामर भिद्यते इति। अनन्तरम् उच्यते ग्रामर अनन्तरं पार्सर् एतदुभयमपि ग्रामर फार्मालिजम् आधारीकृत्य एतत् सर्वं भवति इति उच्यते। किं नाम ग्रामर फार्मालिजम् इत्युक्ते अत्र लिखितं मया पश्यन्तु। ग्रामर फार्मालिजम् नाम स्ट्रक्चर ऑफ ए लैंग्वेज। किं तत् स्ट्रक्चर ऑफ लैंग्वेज इत्यस्य कः आशयः? नाम भाषायाः निर्माणक्रमः वा इत्युक्ते अत्र उच्यते सामान्यतया आङ्ग्लभाषां यदि पश्यामश्चेत् तत्र कश्चन क्रमः भवति। नाम तेनेव क्रमेण अस्माभिः वाक्यानि रचनीयानि भवन्ति। उदाहरणार्थं द बॉय रन्स इति वदामि चेत् भवतां समेषाम् अवगमः भवति, बट आई कैनॉट से द रन्स बॉय, राइट? तत्र कश्चन क्रमः भवति। सो व्हाट इज अ सेंटेंस in English? If someone asks na, they will say there are some productive rules. Productive rules इत्यस्य अर्थः कः? Sentence नाम एवं भवितुम् अर्हति। S goes to NPVP नाम sentence किं भवति? Noun phrase followed by verbal phrase। अस्य कः अभिप्रायः इति वदामि, एकवारं दर्शयामि। अत्र पश्यन्तु, द बॉय रन्स इति वर्तते, द्रष्टुं शक्नुवन्ति वा इदं? शक्यते। द बॉय रन्स इति वाक्यमस्ति। शक्यते शक्यते। एवं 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 तत्र एस् इत्यस्य सेंटेंस इत्यर्थः। इन इंग्लिश दिस इज द रूल। एस् सेंटेंस नाम किमस्ति? एनपी। एनपी नाम नाउन फ्रेज followed by verbal phrase. So this is the construction. So there are some productive rules. नाम केवलम् इदमेकमेव रूल् न, अन्यान्यपि भवितुम् अर्हन्ति, अन्ये केचन नियमाः भवन्ति। सो प्रोडक्शन इत्युक्ते नाम तत्र 2 into 2 to the power of 8 एवं तत्र तत् प्रतिवारं तत्र संख्या वर्धते खलु, 2 to 4 अनन्तरं 2 into 2 into 2 into 2 2 एवमेव नियमानां तत्र क्रमः भवति। तत्र पश्यन्तु एनपी नाम किम् अस्ति इति प्रश्नः भवति। एनपी इत्युक्ते एनपी इत्यस्य पुनः विभागः तैः कृतः। डीटी इत्यस्य डिटर्मिनर इति, डी इत्यस्य डिटर्मिनर इति व्यवहारः आङ्ग्लभाषायाम्, अतः दी इति डिटर्मिनर वर्तते। अनन्तरं एनएन इत्युक्ते नौन्, अतः बॉय इति नामपदम्, अतः नौन्। वीपी वर्बल फ्रेज मध्ये वर्ब भवितुम् अर्हति, अतः रन्स। नाम एतस्य नाम एस् गोस् टु एनपीवीपी इत्यस्य नियमस्य इदमेकं पर्हन्ति। श्रोतुं शक्नुवन्ति वा? शक्नुमः। अत्र पश्यन्तु, तदेव अत्र पुनरेकवारं वदामि। तत्र सेंटेंस नाम किमस्ति इति आङ्ग्लभाषायां पृष्टे सति तत्र बहवः नियमाः वर्तन्ते, तेषु अयम् अन्यतमः वर्तते। एवं एस् गोस् टु एनपीवीपी इति उच्यते तैः। एवमेव एस् गोस् टु एनपीवीपी, पुनः एनपी इत्यस्य पुनः विभागः भवति, पीपी अनन्तरं एन् इति भवति, एन् अनन्तरं पीपी इति विभागः भवति, पुनः पीपी इत्यस्य पुनः विभागः भवति। एवं भवन्तः नियमान् तत्र रचयितुं शक्नुवन्ति। नाम एकैकस्य नियमस्य फलं किमस्ति? अनन्तानां वाक्यानां तावत् तत्र व्युत्पादनमेव, एवं खलु? अहम् एकमेव नियमं यदि लिखामि, तेनैव नियमेन नाम सर्वेषामपि वाक्यानां तत्र उत्पत्तिः भवति इति यः कोऽपि वदति चेत् तत् न युज्यते। अतः नियमाः एवं रचनीयाः, नियमानां तावत् तत्र बाहुल्यमपि अनपेक्षितम्। तत्र नियमाः स्वल्पाः भवेयुः, तेन अधिकानां वाक्यानां व्युत्पादनं यथाशक्ति भवितुमर्हति, तथा अस्माभिः
व्याकरणं रचनीयं। तदेव खलु अस्माभिः दृष्टं। पाणिनीयव्याकरणम् इति पश्यामश्चेत् 400 नियमाः वर्तन्ते। तैः नियमैः सम्पूर्णं तत्र सम्पूर्णा या संस्कृतभाषा वर्तते तत्र यानि वाक्यानि वर्तन्ते तेषां समेषां वाक्यानां विश्लेषणम् अस्माभिः कर्तुं शक्यते. We can do whatever analysis we want to based on those 4,000 rules. Not only in classical, I mean this Laukika Sanskrit, you can do the analysis in Vedic Sanskrit also. Similarly, every language has its own formalism that is called structure. It has its own structure. एवं तत्र पाणिनीय व्याकरणम् इति पश्यामश्चेत् if karta is in third case and prayoga is in passive, then you can say so this is karta. If a word which is in third case, then it can be a possible karta or possible karna. If the kriya pada is in karmani prayoga, right? Karmani prayoge पदद्वयम् अस्ति इति चिन्तयन्तु। तत्र पदद्वयमपि तृतीयविभक्तौ वर्तते। तदा किं भवति? एकं तावत् कर्ता भवितुमर्हति, अन्यत् पदं करणत्वेन रूपेण तत्र क्रियायाम् अन्वयति इति वक्तुं शक्नुमः। इदं तावत् पाणिनीयन् फार्मलिजं भवति। नाम नियमाः एवं रचिताः, एवं तस्य फार्मलिजम् इति व्यवहारः। Formalism nama nothing but the structure of language, how the structure should be in a particular language. For that we have to write some rules. Bhashanam bhavyah bhasha vartante, atah तासां भाषाणां तावत् व्याकरणं कथम् अस्माभिः रचनीयम् इत्युक्ते स्ट्रक्चर् दृष्ट्वा, अनन्तरं कदाचित् इन्फर्मेशन् कुत्र कोड् वर्तते तत् सर्वं मनसि निधाय अस्माभिः एतत् सर्वं लेखनीयमस्ति। गतपर्याये मया उक्तं खलु समानकर्तृकयोः पूर्वकाले इत्यस्मिन् विषये। अतः तदपि तत्र स्ट्रक्चर एव न, अपि तु इन्फर्मेशन् अपि दृष्ट्वा भागवता पाणिनिना सूत्रं रचितम्। एवम् अनन्तरम् अत्र पश्यामश्चेत् पार्सर् माध्यमेन अस्माभिः कारक रिलेशन्स् अनन्तरं नान् कारक रिलेशन्स् इति विभागः कर्तुं शक्यते। कारक रिलेशन्स् नाम क्रियाकारक सम्बन्धः, नान् कारक इत्युक्ते उपपद विभक्तयः याः भवन्ति तासां सम्बन्धः। एवं तत् एकवारं वदामि, अनन्तरम् एतत् तत्र उदाहरणम् अत्र एकवारं दृष्ट्वा तदनन्तरं पुनः उपपदविभक्तीनां विषये अपि एकवारं पश्यामः। अत्र पश्यन्तु, किसान खेता जोताता है, सॉरी किसान खेत जताता है, जत्ता है एक्चुअली, जतता है। हाँ, अस्य अर्थः कः? कृषकः क्षेत्रं कर्षति। That's what you can see in English, farmer plus the farm. अस्य पार्स कथं भवति इति प्रश्नः। How can you parse this particular sentence? So here jata is the kriya pada, which means to plow. And who is the karta? Kisan is the karta, and karma pada is kshetra, khet. That can be represented as this. So this is the kriya pada, and kisan is the karta, and khet is the karma. So this is the analysis of this particular sentence. So we can say this is the parse structure. So this is the parse structure of a given sentence. Okay. So now once we decide this particular thing, basically we have to, think about the morphology also. Parse a sentence. For that they have given this particular diagram actually. Okay. So sentence, first a sentence will be there. So adhuna krishakah kshetram karshati, kisan khet jatta hai. So in this sentence, first we have to get the morphological analysis of this sentence.
What do you mean by morphological analysis? पदानां विश्लेषणं विना, हेलो हेलो, श्रूयते? श्रूयते हाँ मध्ये मध्ये हाँ हाँ हाँ, तत्र कथनमस्ति। इंटरनेट कनेक्शन किंचित् एवं हाँ। अनस्टेबल अस्ति। हाँ, यदि न श्रूयते चेत् मध्ये पृच्छन्तु। अस्तु अस्तु एवं, अस्तु हाँ, वदामि, सूचयामि, चिन्ता नास्ति। एवं एवं एवम् आचार्यः। आम्, तत्र वाक्यं यद् अस्माभिः दीयते यन्त्राय, तत्र एतत् सर्वमपि अपेक्षितं। किमर्थम् इत्युक्ते वाक्यं मया दत्तं, तदनन्तरं वाक्ये विद्यमानानि यानि पदानि वर्तन्ते तत्र लेक्सिकान् इति वर्तते। लेक्सिकान् नाम वोकाबुलरी भवति, शब्दकोशः भवति। एवं लेक्सिकान् इत्यस्य शब्दकोशः इत्यर्थः। ततः अस्माभिः पदानि स्वीक्रियन्ते। एवम् अनन्तरं मोर्फोलॉजिकल एनालाइजर तत्र आगच्छति। तस्य कः अर्थः इत्युक्ते पदानां विश्लेषणम् अवश्यं कर्तव्यम्। पदविश्लेषणं विना अस्माभिः वाक्यविश्लेषणं कर्तुं न शक्यते। अतः पदानि आदौ द्रष्टव्यानि। तत्र वर्ड्स विथ असोसिएटेड ग्रामेटिकल इन्फॉर्मेशन नाम पदानां कः सम्बन्धः वर्तते, अनन्तरं तत्र ग्रामेटिकल इन्फॉर्मेशन इत्युक्ते ग्रामेटिकल इन्फॉर्मेशन इत्यस्य कः अर्थः इत्युक्ते अधुना कृषकः इति वर्तते। कृषकः क्षेत्रं कर्षति इत्येव वाक्यं स्वीकुर्वन्तु। तत् एकवारं दर्शयामि, तेन भवतामपि स्पष्टप्रतिपत्तिः भवितुमर्हति। अत्र इदं टूल वर्तते sanskrit.uohyd.ac.in/scl इति वर्तते। तत्र भवन्तः एतत् सर्वं द्रष्टुं शक्नुवन्ति। तत्र बहूनि साधनानि वर्तन्ते, तानि कदाचित् अहं वक्ष्यामि, किन्तु अत्र अनुसारकम् इति वर्तते। तस्य कः अर्थः इत्युक्ते वाक्यविश्लेषणम् इति। तत्र वयम् अधुना पश्यामः। सॉरी, कृषकः क्षेत्रं कर्षति। इदं वाक्यं मया दत्तं, कृषकः क्षेत्रं कर्षति इति। तत् यन्त्रं करोति वा न वा इति पश्यामः। हाँ, अत्र पश्यन्तु, दृश्यते? द्रष्टुं शक्यते, चिन्ता नास्ति। हाँ, अत्र पश्यन्तु, कृषकः क्षेत्रं कर्षति इत्यस्य किसान क्षेत्र को कृषिकर्म करता है भवतु। तत्र अनुवादम् अनन्तरं पश्यामः। तत्र यन्त्रेण एवं दत्तं, कृषकः कर्ता भवति, क्षेत्रं मुख्यकर्म इति भवति इति तैः उक्तं, कर्म एव भवति, अनन्तरं कर्षति इति क्रियापदम्। अत्र भवन्तः पश्यन्ति चेत् एतत् कृषक इति शब्दः वर्तते, कृषक इति प्रातिपदिकं वर्तते, पुंलिङ्गे वर्तते, प्रथमा विभक्ति, वन् इत्यस्य प्रथमा विभक्ति, एकवचनं रूपं कृषकः इति। अनन्तरं क्षेत्र इति शब्दः वर्तते, नपुंसकलिङ्गे द्वितीय विभक्तौ एकवचनं रूपं भवति। अनन्तरं कृषधातुः वर्तते, कर्तरि वर्तते, लट्लकारः, लटि प्रथमपुरुष एकवचने एवं भवति इति। अत्र भवन्तः एवं द्रष्टुं शक्नुवन्ति। So it is showing two types of analysis. एकं तावत् मुख्यकर्म भवति, एकं तावत् श्रूयते आचार्यः, न श्रूयते। ध्वनिः न श्रूयते आचार्यः। म्यूट् क्रियतां, म्यूट् सर्वैः मुख्यकर्म म्यूट् क्रियतां, तदानीं श्रोतुं शक्यते। हाँ, अत्र पश्यन्तु, तत्र यन्त्रं तावत् पॉसिबल रिलेशन्स दर्शयति। नाम क्षेत्रम् इति कर्षति इत्यत्र कर्षति इत्यनेन साकं कथम् अन्वयति कर्मत्वेन रूपत्र एनाल्स् न श्रूयते वा? ब्रेकिंग अस्ति। अधुनापि न श्रूयते? इदानीं श्रूयते। तत्र एवं वदन् अस्मि अहम्, एतत् सर्वं यद् वर्तते यन्त्रेण यत् प्रोड्यूस् कृतं खलु, कृषक पुम् एकवचन प्रथमा विभक्ति एकवचन, एतत् सर्वं मॉर्फ एनालिसिस् भवति। यदा एनालिसिस् भवति, सर्वैः म्यूट् न कृतं, केचन अन्म्यूट् कृत्वा उपविशन्ति इत्यतः मध्ये मध्ये क्लेशः। नास्ति नास्ति, सर्वे मया कृतमस्ति।
कोऽपि नास्ति, आम्। सर्वे म्यूट् कृतवन्तः, चिन्ता नास्ति। भवतु। तत्र आचार्येण नेट्वर्क् मध्ये प्राब्लम् अस्ति अद्य, अतः मध्ये स्थगनं श्रूयते। एवं वा? आम्। एवम् एवम् अस्तु। तर्हि अत्र पश्यन्तु, अत्र मया इदमेव उच्यते, अत्र एतत् सर्वमपि ई रो मध्ये यद् वर्तते तत्र सर्वमपि एनालिसिस् भवति, मार्फोलाजिकल् एनालिसिस् इति व्यवहारः तस्य, नाम पदविश्लेषणं यावत् पर्यन्तम् अस्माकं पार्श्वे नास्ति तावत् पर्यन्तं वयं वाक्यविश्लेषणं प्रति गन्तुं न शक्नुमः, एवं खलु? पदार्थज्ञानं नाम पदार्थज्ञानं यावत् पर्यन्तं न भवति तावत् पर्यन्तं वाक्यार्थज्ञानं भवितुमर्हति वा? न भवति खलु? अतः मार्फोलाजिकल एनालिसिस अवश्यम अपेक्षितमेव। तदेव अत्र उक्तम्, आदौ मार्फोलाजिकल एनालाइजर भवेत्, तदनन्तरं लोकल वर्ड ग्रुपर इति भवति। तत्र लोकल वर्ड ग्रुपर नाम किम् अस्ति इति अहम् अनन्तरं वदामि। ततः प्राक् मार्फोलाजिकल एनालाइजर विषये किञ्चित् अत्र पुस्तके यद् लिखितं तत् किञ्चित् पश्यामः। तत्र पश्यन्तु, मार्फोलाजिकल एनालाइजर इति विषये मया यदुक्तं तद् अत्रैव लिखितं वर्तते। तत्र कैटेगरी किमस्ति, प्रातिपदिकं किमस्ति, किं तत् नामपदं वा उत सर्वनाम वा, अनन्तरं तत्र धातुः अस्ति चेत् कस्मिन् गणे वर्तते, अनन्तरं नामपदं चेत् कस्यां विभक्तौ अस्ति, एवं कस्मिन् वचने अस्ति, एतत् सर्वमपि अत्र मार्फोलाजिकल एनालाइजर द्वारा अस्माभिः प्राप्तुं शक्यते, तादृशं सर्वमपि इन्फॉर्मेशन। एवं अत्र हिंदी भाषायाम् एकं लिखितम् अस्ति, सो दे हैव गिवन द एग्जांपल लड़के। सो व्हाट इज द एनालिसिस ऑफ दिस वर्ड लड़के? यू कैन सी, सो द रूट नाम नॉमिनल रूट, लड़का is the प्रातिपदिका, root means you can take root as a प्रातिपदिका, so लड़का is the प्रातिपदिका. And what is the category of this particular word, which is a noun? It is a noun. And what type of noun it is? It is a common noun. It's not a proper noun, it is a common noun. And what is the gender of that particular shabda, which is in masculine, pumlinga? And what is the number? Plural. ladke iti bahuvachane asti khalu, atah plural. Person, third person. Case, direct case. So Hindi bhashayam tatra there is an interesting phenomenon in Hindi. You can see only two cases, direct and oblique cases. Direct oblique ichukte, direct ichukte nominative anantara accusative, tada direct case iti vaktum shakyate. Oblique case ichasya ardhah kaha ichukte, यदि नामपदं वा सर्वनामपदं वा अनन्तरं तत्र परसर्ग इति उच्यते, नाम पोस्ट पोजिशन इति उच्यते, के, को, ने, इसलिए नाम के लिए, इमानि तत्र यदि भवन्ति चेत् नामपदानन्तरं उत सर्वनामपदानन्तरं, तर्हि तदनुगुणं नामपदे परिवर्तनं भवति। लड़का घर गया, लड़के ने घर गया, ऐसा लड़का ने काम किया, लड़कों ने काम किया। तत्र लड़कों ने, लड़के अनन्तरं ने इति भवति चेत् तत्र ने इति यत् पोस्ट पोजिशन वर्तते, परसर्गः इति उच्यते, तद् अनुसृत्य लड़के इत्यत्र एकारे तावत् परिवर्तनं भवति, एकारे परिवर्तनं भवति चेत् ओकारः भवति, लड़कों ने इति भवति। सो दैट इज कॉल्ड ऑब्लिक इति। ऑब्लिक इत्यस्य नामपदम अनन्तरं पोस्ट पोजिशन, तत् नॉमिनेटिव अनन्तरं एक्कुजेटिव, नाम प्रथमा विभक्तिम् अनन्तरं द्वितीया विभक्तिं परित्यज्य अन्यत् सर्वमपि ऑब्लिक केस इति वक्तुं शक्यते। प्रथमा विभक्तिम् अनन्तरं द्वितीया विभक्तिम् यदि पश्यामश्चेत् तस्य डायरेक्ट केस इति व्यवहारः हिंदी भाषायाम् एवं वर्तते। यदि इतोपि अग्रे आवश्यकं चेत् अनन्तरं पश्यामः। तो अधुना एवं चिन्तयन्तु, डायरेक्ट केस एंड ऑब्लिक केस, only two cases are there in Hindi. Okay, oblique case is nothing but if a noun or pronoun is being followed by a post position, that is called parasarga, then based on that post position there will be a transformation or change in the namapada or pronoun. Okay, avagatam va? Klesha asti chet pruchyantu aduna. नास्ति नास्ति, अवगतं स्यात्। यदि प्रश्नः सन्देहः सन्ति तर्हि पृच्छन्तु। एवं मध्ये पृच्छन्तु, एवं क्लेशः नास्ति, अहम् अन्यथा न भावयामि, भवन्तः प्रष्टुं शक्नुवन्ति। एवं
ज्ञातं संकोच ज्ञातं एवं संकोचः मास्तु ज्ञातम् एवम् अस्तु तर्हि अग्रे गच्छामि so that's what they have given the information okay अत्र पश्यन्तु पहाना पहाना इति वर्तते पहाना इति यद् वर्तते तस्य रूट किमस्ति इत्युक्ते पहाना इत्येव रूट वर्तते लेक्सिकल कैटेगरी किमस्ति वर्ब वर्तते क्रियापदम् अनन्तरं वर्ब टाइप किमस्ति कॉजिटिव कॉजिटिव नाम अस्माभिः तत्र निजन्त प्रयोगाः भवन्ति खलु व्याकरणशास्त्रे गच्छति गमयति एवं करोति कारयति एवं सामान्यरूपेण भवति खलु तस्य नाम प्रयोजक व्यापारः यत्र भवति तस्य कॉजिटिव टाइप इति व्यवहारः कॉजिटिव नाम अन्यः अन्यं प्रेरयति so that is called causative so that's why they have mentioned causative pehna pehana pahana iti gender masculine vartate पुंलिङ्गे वर्तते अनन्तरं नंबर सिंगुलर वर्तते पर्सन फर्स्ट सेकंड और थर्ड भवितुम् अर्हति इति एतत् सर्वम् उक्तं तत्र टैम विषये अनन्तरं वदामि एवमेव अत्र इन्फर्मेशन् दत्तम् अधुना पश्यन्तु गच्छति इति अहं वदामि गच्छति इत्यस्य एनालिसिस् कथं भवति इत्युक्ते रूट किं भवति गच्छति इत्यत्र गम इति रूट भवति लेक्सिकल कैटेगरी वर्ब भवति अनन्तरं किं भवति इत्युक्ते प्रथमपुरुषे भवति एकवचने भवति अनन्तरम् इतोपि अन्यत् इन्फर्मेशन् किं भवति इत्युक्ते गणः कः इत्युक्ते भ्वादिगणे भवति इति एतत् सर्वमपि अस्माभिः ज्ञातुं शक्यते so this is called the morphological analysis of a given sentence so first you can find the sentence after that the immediate task is to identify the morphological analysis of each and every word once you find the analysis of each and every word so you can reduce the possibilities of the relations why I am saying this particular thing is I will ask you one question. Now anyone can answer this particular thing. I will say Yanam Vanam Gachati. Yanam Vanam Gachati. This is the sentence. So how many possible relations are there in this particular sentence? I am asking you all. Now you can say one by one. Okay. Or else anyone can say. So यानम वनम गच्छति इति वाक्यमस्ति अत्र सम्बन्धान् यः कोऽपि वक्तुं प्रभवति चेत् वदन्तु यानं कर्ता यानेन वनं गच्छति इति न यानं वनं गच्छति यानं कर्ता भवति खलु यानं वनं इति कर्म भवति तदेव एकं निमेषं तत्र यानं वनं गच्छति इत्युक्ते यानेन वनं गच्छति इति न यानमेव वर्तते यानं वनं गच्छति सत्यं सत्यं वनं गमयति इत्येव यानमिति वाहनमित्यर्थः यानमित्युक्ते इत्येव वक्तव्यमस्ति यानं स्वमेधया न गच्छति खलु तदेव तत्र कर्म यानं नास्ति नास्ति तत्र एवं यानं वनं गमयति अनन्तरं यानं वनं गच्छति इत्यत्र यानम् इत्यस्य लक्षणया मया अर्थः स्वीक्रियते यानस्थ पुरुषः इति यानं शब्दस्य तत्र लक्षणया मया यानस्थ पुरुषः इति अर्थः उक्तः अस्तु नाम तर्हि अधुना भवन्तः वदन्तु यानं शब्दस्य यानस्थ पुरुषः लक्षणया सः अर्थः स्वीकृतः तर्हि यानं वनं गच्छति इत्यत्र एनालिसिस् कथं भवति मॉर्फोलॉजिकल एनालिसिस् कथं भवति यानं कर्तृपदं भवति एवं वनं गमन कर्मणः कर्म भवति गच्छति इति क्रिया भवति इति वक्तुं शक्यते एवं अस्माकं बुद्धौ एकमेव विश्लेषणं भवति खलु यानं कर्ता अनन्तरं वनं कर्म इति किन्तु यन्त्राय तावत् कथं भवति इत्युक्ते मॉर्फोलॉजिकल इन्फर्मेशन् भवति यानं यान शब्दः नपुंसकलिङ्ग प्रथमविभक्तौ एकवचनं भवति रूपं यानमिति एवमेव यानम् इत्यस्य नपुंसकलिङ्गे द्वितीयविभक्तौ एकवचनं रूपं यानमित्यपि भवति तर्हि वनम् इत्यस्यापि अयमेव क्रमः तर्हि कदाचित् यानं कर्म भवितुमर्हति कदाचित् वनं कर्तापि भवितुमर्हति एवं खलु यानं कथं
यानं कथं कर्म भवितुम् अर्हति न कदापि न कदापि नास्ति नास्ति आचार्याः दर्शने भवतु यन्त्रस्य विषये उच्यते मया तत्र अनन्तरं रूल आउट कर्तुं शक्यते वी कैन रूल आउट द अदर पॉसिबिलिटीज बट if we give this particular information then we have to think these possibilities, right? We know that we have that world knowledge. नाम अस्माकं बुद्धिः वर्तते ओहो एवं न करोति न कर्तव्यम् एवं खलु किन्तु यन्त्र यदि दीयते चेत् it will produce these type of analysis out of those we have to identify based on the context, right? So these are the analysis. So if assume that if a machine produce so many possibilities, so here this is a ambiguous sentence nama tatra ambiguity बहु अधिकं वर्तते अन्यत् किमपि वाक्यं स्वीकुर्वन्तु तत्र आचार्यः तत्र असिः छिनत्ति इतिवत् प्रयोगः भवति चेत् असिः छिनत्ति इत्यत्र तादृश प्रयोगः अधुना इतिवत् नास्ति इतिवत् अत्रापि यानं वनं गच्छति इत्युक्ते यानस्थस्य पुरुषस्य कंट्रोल नष्टो अभवत् एवं च यानं स्वयमेव गच्छति इतिवत् भवति चेत् तदेव उच्यते मया. That's what I said, that if you have that sort of context in your mind then it will, you can say okay the machine has produced two analysis so I have to take a particular analysis. Okay, यन्त्रेण एवं प्रोड्यूस् कृतं तद् अस्माभिः अन्यतर स्वीकर्तुं शक्यते अन्यतर विश्लेषणं यद् वर्तते तत् स्वीकर्तुं शक्यते. अधुना विश्लेषणद्वयं तत्र यन्त्रेण तत्र प्रोड्यूस् कृतं चेदपि अस्माभिः तत्र अन्यतर एकं विवक्षानुगुणं भवन्तः स्वीकर्तुं शक्यन्ते. तत्र नास्ति विप्रतिपत्तिः. कुतः एतत् सर्वम् उच्यते मया इत्युक्ते तत्र मार्फोलाजिकल् एनालिसिस् यद् भवति तद् मुख्यं भवति. यतोहि तद् दृष्ट्वा एव खलु एतत् सर्वमपि वाक्ये परिवर्तनानि भवितुमर्हन्ति. Are you able to follow this thing whatever I am saying? यतोहि तत्र कदाचित् नाम नपुंसकलिङ्गे द्वितीय नाम वनशब्दः नपुंसकलिङ्गः अस्ति अनन्तरं द्वितीयविभक्ते एकवचनम् अस्ति वनमिति अतः कर्म इति मार्क् कृतं. कदाचित् प्रथमविभक्तौ अस्ति इति स्वीक्रियते चेत् कर्तृत्वेन रूपेण तत् अङ्कनं करोति. So morphological analyzer plays a vital role in this particular parser thing actually. So that's what I am going to say. I don't know if I am clear or not. Yes sir, you are clear. It's clear. यन्त्रस्य संशयः भविष्यति इति खलु यानम् इति वनमिति No, यन्त्रस्य confusion संशयः भविष्यति. न confusion नास्ति. यन्त्र नाम why I said all these stories how morphological analyzer plays a vital role in the parser. Okay. So if you have a sentence which is ambiguous, I mean you can say more or less, I mean 2 or 3 analyses are possible. So out of those analysis which one is the apt one, that you have to decide. The machine has produced these things. Maybe for some other person your analysis, your intention is not valid. Oh no, your intention, whatever you are intending, so this ana is the karta and vana is the karma, that intention is correct for you, but some other person has some other thoughts. So he has said that okay, this is not my intention, so yana itself is going. So for vanam has some other meaning, so then the second possibility may correct, right? So here based on the morphological so that can produce various types of meanings, different meanings. Various types of parsers with relations. Okay. Okay. नाम यन्त्रमाध्यमेन अस्माभिः बहूनि विश्लेषणानि उत्पादयितुं निष्पादयितुं शक्यते. तत्र यानि विश्लेषणानि भवन्ति तेषु किं वा उत्तमं विश्लेषणं नाम प्रकरणानुसारं तत् अस्माभिः चेतव्यमस्ति. तत्र यन्त्रेण यानि विश्लेषणानि प्रदर्शितानि कदाचित् तानि तत्र न युक्तानि भवितुम् अर्हन्ति, किन्तु कथं नाम यन्त्रं किं कथं करोति इत्युक्ते व्याकरणं दृष्ट्वा एतदपि पासिबिलिटी भवति इदमपि पासिबिलिटी भवति इति तत्सर्वं मार्क् करोति खलु. नाम
भवतां पार्श्वे यावन्ति विश्लेषणानि भवन्ति तदनुगुणं तत्र नाम मार्फोलॉजिकल एनालिसिस भवन्ति तावन्ति विश्लेषणानि तत्र वर्धन्ते। अधुना यानवनम् इत्यत्र Okay. एनालिसिस नाम 2 पार्ट्स् आगच्छन्ति, एकदा कर्ता एकवारं कर्म, एवं खलु। तर्हि विश्लेषणद्वयम् आगतम्। अधुना चिन्तयन्तु तादृशम् यदि इतोपि पदद्वयं तत्र योजितं मया तर्हि अष्टविश्लेषणं कदाचित् भवितुम् अर्हन्ति। So why I said this entire thing is to understand the basic concept of morphological analysis. So if you don't have the morphological analysis, it is very difficult for a system to identify, not only for a system, for humans also. Sometimes we will not bother about the morphological analysis. Pada vishleshana vayam na pashyamah. Iti vayam samyak pashyamah, oho atra अन्यत् तत्र possibility वर्तते, अतः इदमपि भवितुम् अर्हति इति वयं पश्यामः, एवं खलु। तर्हि यन्त्राय तावत् इन्फर्मेशन् युगपत् मया दीयते, तर्हि यन्त्रं युगपत् बहूनि विश्लेषणानि दर्शयितुं शक्नोति। तदनन्तर अस्माभिः वाक्यविश्लेषणं कर्तुं न शक्यते इति आहत्य अस्य सम्पूर्णस्यापि मार्फोलॉजिकल एनालाइजर इत्यस्य सारांशः। इतोपि केऽपि संशयाः सन्ति चेत् प्रष्टुम् अर्हन्ति भवन्तः। अत्र निमेषद्वयं स्थगयामि। एकेऽपि संशयाः आचार्याः, आम्, मम एकः संशयः अस्ति। इदानीं यथा वनं यानम् इत्यनयोर्विषये कदाचिदिदं कर्तृपि स्यात् कदाचिदिदं कर्म अपि स्यात् इति यथा वदति, तुल्यया रीत्या यदि कदाचित् मया एकस्मिन् वाक्ये हस्ताभ्याम् इति प्रयुक्तं चेत् तत्र इदं करणमपि अनन्तरं सम्प्रदानमपि अपादानमपि इति प्रदर्शयति इति खलु आशयः? अवश्यं, सत्यं सत्यं, भवता सम्यक् गृहीतम्। एवम् आमाम् एवं तत्र विवक्षानुगुणं तत्र इदानीं चिन्तयन्तु, एकं निमिषम् अहं वदामि। तत्र हस्ताभ्याम् इत्यत्र हस्ताभ्यां सह कार्यं करोति इति वर्तते। इति कश्चन पुरुषः हस्ताभ्यां कार्यं करोति, एवं तत्र करणाकांक्षा वर्तते, सम्प्रदानाकांक्षा वर्तते वा कृधातोः? नास्ति। एकं चिन्तनीयम्। एवम् एवम् अनन्तरम् अपादानाकांक्षा अस्ति वा? नास्ति। तर्हि यन्त्रेण यद्यपि तत्र एनालिसिस् प्रोड्यूस् कृतम्, इट् हेस् शोन् दट् हस्ता तृतीया विभक्ति बहु द्विवचने हस्ताभ्यां, हस्ता चतुर्थी विभक्ति द्विवचन फॉर्म इज हस्ताभ्यां, हस्ता पंचमी विभक्ति द्विवचन फॉर्म इज हस्ताभ्यां. It has produced all the analysis, but how that particular thing is related to the kriyapada, that we have to analyze. नाम क्रियापदेन साकं तस्य कः सम्बन्धः, कथं केन रूपेण क्रियापदेन तस्य अन्वयः वर्तते इति तत्र अस्माभिः रूल्स् लेखनीयम्। आम्, अर्थात् सम्भवं यन्त्रं ददाति, अस्माभिः निश्चयः कर्तव्यः। अवश्यम् अवश्यम् अवश्यं, समीचीनम्। एवं सम्यक्। इतोपि अग्रे गच्छामः वा? तर्हि अस्तु, गच्छामः। आम् अवश्यम्। आम्, अनन्तरम् आगच्छति लोकल् वर्ड् ग्रूपर् इति। तत्र मया अत्र लिखितं पश्यन्तु, सारी एतत् कारक रिलेशन्स् अनन्तरं नान् कारक रिलेशन्स् विषये किञ्चित् एकवारं दर्शयामि यन्त्रमाध्यमेनैव। मया एकं वाक्यं दत्तमस्ति, दण्डेन घटः अस्ति इति। एवम् अत्र पश्यन्तु, एनालिसिस् दत्तं यन्त्रेण। पश्यन्तु, दण्डेन इति हेतुः वर्तते, वस्तुतस्तु सत्ताक्रियायाः, अनन्तरं घटः कर्ता वर्तते इति। एवं किम् इदं युक्तं वा? हलो,
नास्ति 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 कथम् अन्वयः कथं भवेत् वस्तुतस्तु अत्र कश्चन कर्ता अस्माभिः अनुमेयः कर्ता उदाहरणार्थं घटः कर्ता अस्ति खलु हा घटः कर्ता अस्ति अस्ति इति प्रयोगात् दण्डेन घटः घटः कर्ता अस्ति अस्ति इति प्रयोगात् दण्डेन घटः अस्ति एवं दण्डेन आम्। घटः अस्ति आ। वस्तुतस्तु अस्य शाब्दबोधः कथं भवति दण्डहेतुकघटकर्तृकसत्ता इति खलु आम् एवं तर्हि अत्र हेतुः वस्तुतस्तु कदाचित् अत्र हेतुविषये किमर्थं मया इदं स्वीकृतम् इत्युक्ते हेतुः यद्यपि उपपदसम्बन्धः भवितुमर्हति नाम क्रियापदेनापि भवितुमर्हति क्वचित् तावत् क्रियापदं विनापि भवितुमर्हति अन्येन पदेन खलु तत् प्रदर्शयितुं मया इष्टः किन्तु अत्र अन्यद् वाक्यं दर्शनीयमस्ति पुस्तकं विना पठितुं न शक्नोमि तत्र पुस्तकेन विना इत्यपि वक्तुं शक्यते खलु आमामां तत्र पृथक् विना नानाभिः तृतीया अन्यतरस्याम् इति वर्तते खलु तृतीया द्वितीया पञ्चमी अपि भवितुमर्हति तत्र पश्यन्तु अत्र पुस्तकम् इत्यस्य विना इति इत्यत्र कश्चन सम्बन्धः वर्तते तत्र सम्बन्धः एतैः एवम् उपस्थापितः नाम विना इत्यस्य विनार्थः कश्चन सम्बन्धः वक्तव्यः वस्तुतस्तु एतावत्पर्यन्तं तैः न निश्चितम् अस्माभिः अतः सामान्यतः विनार्थः इति लिख्यते अनन्तरं पठितुम् इति सहायकक्रिया वर्तते शक्नोमि इत्यस्य न इति प्रतिषेधः वर्तते अत्र उपपदसम्बन्धस्य अङ्कनम् एवं भवति एवं पठितुम् इति सहायक्रिया कथं भवति तुमनन्तः अव्ययं खलु तुमनन्त अवयवं वर्तते वस्तुतस्तु तत्र शकदृशज्ञाग्ला इति वर्तते खलु तेन सूत्रेण तत्र एवं सहायक्रिया इति अस्माभिः उच्यते अस्तु एवं एवं तर्हि एतत् सर्वं नाम नियमाः अस्माभिः तत्र निर्दिष्टाः तान् नियमान् अनुसृत्य यन्त्रं तावत् इदं विश्लेषणं दर्शयति तत्र अत्र यदि नुदन्ति चेत् भवन्तः द्रष्टुं शक्नुवन्ति विश्लेषणानि कथं भवन्ति इति पश्यन्तु पुस्तकम् इत्यस्य विश्लेषणं नपुंसकलिङ्गे द्वितीयविभक्ति एकवचनमस्ति विना इति अव्ययं पठितुम् इति अव्ययं कृत् प्रत्ययः तुमुन्नन्तः वादिगणे अस्ति एवं रूपेण कदाचित् अत्र बहूनि विश्लेषणानि भवितुमर्हन्ति ततः किम् अस्माभिः चेतव्यम् इति तदर्थम् अत्र एवम् अस्माभिः काचित् कश्चन प्रकल्पः प्रदत्तः येन अस्माभिः अभीष्टं विश्लेषणं द्रष्टुं शक्यते अस्तु एतावत्पर्यन्तं यद् दृष्टं तत् मार्फोलॉजिकल एनालाइजर विषये वर्तते अधुना अत्र लोकल वर्ड ग्रूपर विषये अहं किञ्चित् वदामि तत्र लोकल वर्ड ग्रूपर इत्यस्य अर्थः कः इत्युक्ते एतैः किञ्चित् लिखितं पश्यन्तु द फंक्शन ऑफ दिस ब्लॉक इज टू फॉर्म द वर्ड ग्रुप्स ऑन द बेसिस ऑफ द लोकल इन्फॉर्मेशन तस्य कः अर्थः लोकल इन्फॉर्मेशन इत्युक्ते इन्फॉर्मेशन बेस्ड ऑन एडजेसेंट वर्ड्स तत्र अधुना इतः प्राक् कुतः मया तद् उदाहरणं स्वीकृतम् इत्युक्ते पठितुं शक्नोमि इति एकं यूनिट अस्माभिः स्वीक्रियते वा उत व्यस्तम् इति स्वीक्रियते वा इति प्रश्नः एवमेव मैं घर जा रहा हूं हिंदी भाषायां वदामश्चेत् वक्तव्यं चेत् मैं घर जा रहा हूं इति एकं वर्तते तत्र मैं घर जा रहा हूं तत्र कति पदानि वर्तन्ते इत्युक्ते पदस्य डेफिनेशन तत्र मध्ये स्पेसेस भवन्ति इति कृत्वा तत् पदम् इति अस्माभिः न मन्तव्यं मैं घर जा रहा हूं इति एकमेव पदं भवति एवं तस्य एकमेव पदमिति कथम् अस्माभिः निश्चीयते इत्युक्ते तत्र पदानि नाम पदानां सन्निधिः कश्चन वर्तते तत् सर्वं दृष्ट्वा अस्माभिः इदम् एकं पदं भवितुमर्हति यतोहि तद्विना अन्वयः अस्माभिः कर्तुं न शक्यते अधुना घर इत्यस्य जा इत्यनेन सम्बन्धः वा नास्ति चेत् रः इत्यनेन सम्बन्धः वा उत हू इत्यनेन सम्बन्धः वा
इति क्लेशः भवति। अतः हलो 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 आचार्याः आचार्याः शृणुमः। आचार्यः श्रूयते, भवतां ध्वनिः श्रूयते। हा अधुना म्यूट् कृतं खलु, अधुना अन्म्यूट् कृतं। हा भवतु। तत्र अत्र एकम् उदाहरणं दत्तं पश्यन्तु। लड़के अध्यापक को हार पहना रहे हैं, बॉयज आर गार्लैंडिंग द टीचर, दैट इज द सेंटेंस। लड़के मीन्स बॉयज, अध्यापक को नाम तत् एकं वर्तते, नाम तत् एकं पदं वा उत किम् इति अग्रे पश्यामः। हार पहना रहे हैं इति एकम् अस्माभिः स्वीकरणीयम्। अनन्तरम् अध्यापक को इति एकम् अस्माभिः स्वीकरणीयम्। यूनिट तस्य लोकल वर्ड ग्रुपिंग, नाम ग्रुपिंग इत्युक्ते व्यस्तपदानि यानि वर्तन्ते तेषां पृथक् अस्माभिः प्रयोगः न कर्तुं शक्यते। स सर्वदा डिपेंडेंट भवति, परतन्त्रः भवति चेत् तदा अस्माभिः अस्य उपयोगः कर्तुं शक्यते। लड़के अनन्तरं को हार पहना रहे हैं इति वक्तुं न शक्यते अस्माभिः। तत्र कस्य इति आकांक्षा उदेति, अतः अध्यापकः इति अवश्यं तत्र उपदिष्टते। अतः लड़के अध्यापक को हार पहना रहे हैं। तर्हि को इत्यस्य ने इत्यस्य नाम प्रत्ययानां तावत् पृथक् अस्माभिः प्रयोगः कर्तुं न शक्यते खलु, केवल प्रत्ययानाम्। अतः अध्यापक को इति एकं पदम् अस्ति, एकं ग्रुप् क्रियते, तस्य क्रियापदेन साकं सम्बन्धः वर्तते। एतस्यैव लोकल वर्ड ग्रूपर इति व्यवहारः। सो व्यस्तानि पदानि यानि वर्तन्ते पृथक् प्रयोग अनर्हाणि यानि पदानि वर्तन्ते तेषां पदानाम् एकं ग्रुप् क्रियते, तस्य लोकल वर्ड ग्रुपिंग इति व्यवहारः। तत् कथं क्रियते? अत्र एकं पदमस्ति, जा इत्यस्य को इत्यनेन साकं सम्बन्धः कर्तुं न शक्यते। जा इत्यस्य राः इत्यनेनैव सम्बन्धः भवितुमर्हति, न तु को इत्यनेन सह। तदा अस्माभिः नियमाः लिख्यन्ते, प्रयोगाः अपि एवमेव भवन्ति खलु। अतः यत्र सम्बद्धानि पदानि वर्तन्ते, नाम सन्निहितानि पदानि यानि वर्तन्ते, तेषां तत्र समूहः अस्माभिः निश्चीयते, तस्यैव ग्रूपिंग। कथं? लोकल वर्ड ग्रूपिंग इति उच्यते। तत् कार्यं तावत् लोकल वर्ड ग्रूपर इत्यनेन अस्माभिः कर्तुं शक्यते। अत्र पश्यन्तु, अत एव अत्र एतैः उक्तम्, आदौ मॉर्फोलॉजिकल एनालिसिस भवति, अनन्तरं लोकल वर्ड ग्रूपर भवति, अनन्तरं कोर पार्सर भवति। कोर पार्सर नाम किमस्ति इति यतः प्राक् अस्माभिः दृष्टम्। एतत् सर्वमपि नाम क्रियाकारक संबंध, एतत् सर्वं मया दर्शितं खलु। एतस्य पार्सर इति व्यवहारः। कोर पार्सर इत्यस्य व्यवहारः कः इत्युक्ते यत्र क्रियाकारक भाव संबंधः वर्तते, एवमेव कदाचित् भवन्तः उपपदविभक्तीनां क्रियापदेन साकं कश्चन सम्बन्धः भवितुमर्हति। एतत् सर्वमपि नाम कारक रिलेशन्स् एंड नॉन कारक रिलेशन्स्, वेयर यू कैन फाइंड these relations, that is called core parser. So you can find these relations in a core parser. नाम core parser मध्ये, core नाम प्रधानं भवति, तत्र अस्माभिः एतानि विश्लेषणानि द्रष्टुं शक्यन्ते। अतः एतेषां कोर पार्सर इति व्यवहारः, तत्र इमानि विश्लेषणानि भवितुम् अर्हन्ति इति। तत्र पश्यन्तु, अत्र किञ्चित् लिखितं, द कोर पार्सर विषये किञ्चित् वदामि। कोर पार्सर मेक्स यूज ऑफ द आइडियाज ऑफ आकांक्षा एंड योग्यता फ्रॉम पाणिनियन ग्रामर। वयं जानीमः आकांक्षा नाम किं भवति, योग्यता नाम का भवति इति वयं सर्वेपि जानीमः, संस्कृतज्ञाः। सो आकांक्षा in English you can say expectancy. The verb expects something. Maybe definitely you can expect the कर्तृपद and the कर्मपद. क्रियाकारक आकांक्षा भवति खलु। आकांक्षा इत्यस्य एक्सपेक्टेंसी इति व्यवहारः। नाम गच्छति, कः गच्छति? कश्चन रामः, रामः गच्छति। अतः रामः गच्छति अनयोः मध्ये कश्चन सम्बन्धः वर्तते, कर्तृत्वेन रूपेण रामः तत्र क्रियायां गमनक्रियायाम् अन्वेति। एवम् अनन्तरं
फेमस एग्जांपल वर्तते अग्निना देवदत्तः अग्निना वृक्षान् सिञ्चति इति. According to Nayayikas, this is not a valid sentence. All right? Am I correct or not? नाम नैयायिकानां दृष्ट्या इदं वाक्यम् अस्ति इति वक्तुं न शक्यते. कुतः? योग्यताविरहात् अर्थाभादो योग्यता नास्ति इति कृत्वा. किन्तु अकॉर्डिंग टू वैयाकरणास् दिस इज अ वैलिड सेंटेंस. सो देवदत्तः अग्निना वृक्षान् सिञ्चति. इफ यू टेक दिस पर्टिकुलर सेंटेंस, so here you can see the expectancy. Even though you know there is no such knowledge, आई भो कथं वा वृक्षान् अग्निना सह सिञ्चति इति प्रश्ने कश्चन लाक्षणिकप्रयोगः पुष्पवृष्टिः भवति, पुष्पाणां वृष्टिः भवति इति उच्यते खलु. तद्वत् बाणवृष्टिः वर्तते, तद्वत् अग्निवर्षेण एवं करोति इति किमपि किमपि वक्तुं शक्यते. किन्तु नैयायिकानां तावत् इदं वाक्यं नास्ति तेषां दृष्ट्या, किन्तु वैयाकरणानां वाक्यं वर्तते. तत्र योग्यता नास्ति इति उच्यते. कदाचित् मया आदौ उक्तं खलु हरिः शशकं भक्षयति इत्यस्मिन् उदाहरणे हरिः इत्यस्य यदि अर्थः अहं मण्डूकं स्वीकरोमि चेत् मण्डूकः शशकं भक्षयति इत्युक्ते तथा तादृश योग्यता नास्ति, एवं खलु. अतः हरिशब्दस्य तत्र मण्डूकः इति अर्थः अस्माभिः वक्तुं न शक्यते, योग्यता नास्ति इति कृत्वा. अतः एतत् सर्वं क्लूस् अस्माभिः पाणिनीय व्याकरणम् अनन्तरं न्यायशास्त्रं पदवाक्य प्रमाणशास्त्राणि यानि वर्तन्ते ततः अस्माभिः स्वीकृत्य यत् इतः प्राक् मया प्रदर्शितं पार्सर् तत् सर्वं निर्मितं वर्तते. एवम्. इतोपि संशयाः सन्ति वा? एतावत् पर्यन्तं यत् उक्तं तत्र सम्यक् ज्ञातं. संशयं प्रष्टुं शक्नुवन्ति. अनन्तरं वस्तुतस्तु इतोपि किञ्चित् पाठनीयमस्ति मया. स्ट्रक्चर ऑफ पार्सर मया किञ्चित् उक्तं. मॉर्फोलॉजिकल एनालाइजर, लोकल वर्ड ग्रुपर, कोर पार्सर इति अद्य यावत् शक्ति मया पाठितं. पुनः सोमवासरे मॉर्फोलॉजिकल जनरेशन किं भवति, वस्तुतस्तु एनालिसिस अपेक्षितं वा न वा इति प्रश्नः वर्तते. अधुना पश्यन्तु, व्हाई डू वी नीड. तदेव प्रश्नम् उद्युक्ता आसम्. यतोहि वयम् एतत् सर्वं ज्ञात्वा एव कंप्यूटर् यन्त्रं प्रति एतत् दद्मः खलु. एवञ्च एतस्य आवश्यकता कुत्र वर्तते इति मेशिन् ट्रान्स्लेशन् मध्ये भवति. वस्तुतस्तु तथापि तत्र कदाचित् एवम् अर्थविषये विवक्षादिगाः विषयाः भवन्ति खलु. एवं तदेव तत्र पदम् इदं पदं नाम अस्य पदस्य विश्लेषणं यदि पश्यामश्चेदेव खलु अस्माभिः सम्बन्धोपस्थापनं कर्तुं शक्यते. एकस्य पदस्य विश्लेषणं अज्ञात्वा ततः तत् मया एवम् उच्यते. नौ थिंक फ्रॉम द कंप्यूटेशनल पर्सपेक्टिव. यन्त्रस्य यन्त्रानुगुणं भवन्तः चिन्तनं कुर्वन्तु. व्हाई डू वी नीड द मॉर्फोलॉजिकल एनालाइजर? So whatever we have discussed so far, that is fine. Now morphological analyzer इति एकं टूल वर्तते, साधनं वर्तते. तस्य उपयोगः कुत्र भवति, किमर्थम् एतत् सर्वं? पश्यतु, मम पार्श्वे डिक्शनरी अस्ति. डिक्शनरी मध्ये सर्वाण्यपि रूपाणि वर्तन्ते, तदा करोमि अहं. तर्हि मॉर्फोलॉजिकल एनालाइजर इत्यस्य आवश्यकता भवति वा इति एकवारं भवन्तः विचिन्त्य आगच्छन्तु. What is the necessity of morphological analyzer in NLP? एकवारं भवन्तः सर्वेपि विचिन्त्य आगच्छन्तु. पुनः सोमवासरे तद् अस्माकं यासां भाषाणां ज्ञानं नास्ति, तादृशानां भाषाणां परिवर्तने एतस्य आवश्यकता स्यात्. तदेव भवन्तः चिन्तयन्तु. अधुना न वदामि अहं, भवन्तः चिन्तयन्तु, सम्यक् विचिन्त्य आगच्छन्तु. सोमवासरे वयं सम्यक् चिन्तनं करिष्यामः. Discuss all those things, and maybe on Monday I will discuss the importance of morphological generator and morphological analysis, and after that we will go for the Paninian parser actually. So what is the concept of Paninian parser? And they have mentioned some Lakshan charts and all things. So I have prepared that syllabus,
So there I have mentioned these things. So we will discuss those things in detailed manner. Okay. Okay, sir. Thank you. Okay. Thank you. अधुना एके संशयाः सन्ति चेत् भवन्तः प्रष्टुं शक्यन्ते. If you have any doubts, I will clarify regarding today's class or previous classes. आचार्य धन्यवादः. हाँ, धन्यवादाः. सम्यक् निरूपितम्, अवश्यं ज्ञातं, भवताम् आशयः ज्ञातः. आचार्य धन्यवादः. धन्यवादः. तर्हि सोमवासरेपि यथावत् 7:00 वयं सर्वेपि पुनः मिलामः. प्रणामः. धन्यवादाः आचार्याः. धन्यवादः. निश्चयेन अत्र समापयामः इति चिन्तयामि. एवं सोमवासरे अद्य यथा सर्वे समये एव आगतवन्तः तथा एव सोमवासरेपि आगच्छन्तु इति प्रार्थयामि. 6:30 अहं लिङ्क् प्रेषयिष्यामि. कोऽपि क्लेशः अत्र लोगिन् कर्तुं कोऽपि क्लेशः अस्ति तर्हि वाट्सप् ग्रूप् मध्ये स्थापयतु. अस्तु, धन्यवादाः. धन्यवादाः. धन्यवादः.